सारे इसको करते हैं आरती, सब उतारो तेरी आरती। महावरुणेन्द्र रुद्रमरुता स्तुन्यन्ते दिव्यैस्तवै परवेदै सङ्गव्रत उपनिषदो गायन्ति जगसामगा। ध्यानावस्थित तद्गतेन मनसा पश्यन्ति जगज्योगिनो यस्यान्ते सुमाधवं श्री विष्णवे नमः। श्री विष्णवे नमः। पवित्र पवित्र वासरवस्त्रगतविमङ्गजास्मिन् सभयन्तरः शुचिः पापं पापकर्मं पापात्मा पापसम्भवः त्राहि मङ्गस्य पुण्डरीकाख्यो सर्वपापो हरो हरि सर्वक्लेश हरो हरि सर्वदुःख हरो हरि। वटमन्त्रस्य तुलबिन्दु श्री गायत्री छन्द भरद्वाज गोत्रं राजा नामधेय संग भट्टुधारण विधियोगाथासि कुसुमस्यामं पद्माख्यं पित्तवाससं कदम्बमलिनं कृष्णं धायतं नास्ति दुर्गति लाभस्ते संग जयते संग पुण्यं पुण्यं वस्तु विज्ञापनं मुच्यतं गोब्राह्मणभ्यो राज्ञप्रदानं कर्म आरम्भे शुभं भवन्तु शुभं भवतु। ॐ सर्वमङ्गले मङ्गले वरण्यं नारायणं नमस्कृत्यं सर्वकर्माणि धारयते। अभिव्यत्यात सिद्ध्यात दासुरासुरो सर्वविघ्न विनाशाय गणाधिपतये नमः। वाणी हिरण्यगर्भाभ्यो नमः। उमा महेश्वराभ्यो नमः। चन्दनस्य पवित्र पापनाशनं आपदां हरति नित्यं लक्ष्मी वसति सर्वदा। एकनेत्यं सजन्ते श्रेयं दिव्यं चक्षुरावतं संपरिविघ्नमस्तु। सहस्रधाराय सहस्रमृतवे सहस्रशिरसि बाहवे सहस्रनमने जुगधारे नमो नमः। विघातं महाभागं विनाशकारकं प्रभु नमस्ते प्रदवानं ज्ञानरूपाय चक्षुषे। सर्वलक्षणं सम्पन्नं मध्येन्दुकुतशेखराय सुरूपिराय गुरुसुताय विष्णुर्विष्णु शुक्ला वरमधरं विष्णुं शशिवर्णं चतुर्भुज प्रसन्न वदनक ध्याये सर्वविघ्न प्रसन्न स्मृते सकल कल्याण भाजनं यत्र जायते पुरुषोत्तमं नित्यामि व्रजामि शरणं गरे। लक्ष्यं शरणं विष्णु विष्णु अद्य पुण्यानि विशिष्टानि भूप्रदेशे भारतवर्षे जम्बूद्वीपे वेद ब्राह्मण समिते धर्म अर्थ काम मुख्य चतुर्वर्ग फल आदि भौतिकवादी जन्मित त्रिताप बंधन मुक्त निमित्त कायिक वाचिक सांसारिक सर्वग्रह निवारणैक अशुभ फल ज्ञार्थे शुभ फलमस्तु नमस्ते प्रदवानं ज्ञान रूपाय चक्षुषे मणिभद्रं कर्णभ्यं नमस्ते प्रदवानं सन्त पद्मलोकस्थैव गृहाणं परमेश्वराय मय्या निवेदितं भगवती मम कल्याण हेतवे। अद्य भरद्वाज पुत्र राजा नामधेय संग शुभ फल ज्ञाते श्री संक्रांति होम संकल्पितार्थे क्रियते तारवार नक्षत्र राजोग लग्न मुक्त कंचके सुगुण विधि विशेषण पुण्यतिथानि धर्म अर्थ काम मुख्य चतुर्वर्ग फलदार्थे आदि भौतिक आदि जन्मित त्रिताप बंधन मुक्त निमित्त कायिक वाचिक सांसारिक सर्वग्रह निवारणैक अशुभ फलकार्थे अर्थवर्ते वर्तमाने कलियुगे जगन्नाथस्य बौद्धवतारे वृदतात विद्यन्ति स्वयं दिव्यं चक्षुरावते तया युगे अद्य त्यानवे सिद्धिं विंश सजन्ति सुरये अतल वितल रसातल भूतल स्वतल रथातल पाताल भूलोक स्वलोक तपलोक इहलोक अमरावती जम्बूद्वीप दण्डकारण्य चम्पकारण्य कुकारण्य बदरिकारण्य अद्य सहत सजन्ति महेन्द्र श्री सद्गुरु श्री साईनाथ महाराज अभय चरणारविन्द जुगले सिद्ध संकल्प काले भवन्तु न। जजाग्रतं दुरंगमं ज्योतिषं ज्योतिरेकं तन्ने मनः शिव संकल्पमस्तु। एकादशता फलदा भवन्तु तस्य स्वामी प्रयसमे सहस्रधारयं सजन्ति श्रय दिव्यं चक्षुरावतं सम परिविघ्नमस्तु। ओम नमः परम गुरु। चिन्ता करन्ति। संसार दावा नळलीडलोके त्राणाय कारुण्य घन घनतम रतस्य कल्याण गुणान्वस्य वन्दे गुरु श्री चरणारविन्द वन्दे गुरु श्री चरणारविन्द। महाप्रभु के तानरत्य गीता बादित्य बाद्य मनसारसेन रोमाङ्कश्रो सुरघन भानो वन्दे गुरु श्री चरणारविन्द वन्दे गुरु श्री चरणारविन्द। देदीप्यमानं नयनाभिविष्णु कस्तूरिका गन्धमयेन जुकोदं विविध पुष्पे रुरुधावमानं दिव्यार्चन श्री कुरुमाम किरणं सर्वलोकिनं सम्पन्नं मदेन्दुकुतशेखराय सुरूपिराय गुरुसुताय गजाननाय सिद्धिप्रदो कामद नमस्ते प्रदवानं त्वं चरणारविन्द जुगले पुष्पाञ्जलि समर्पयामि। गुरुदेव देवाय तस्मै नमः देवाय तस्मै नमः। त्वं चरणारविन्दे भक्ति पुष्पाञ्जलि समर्पयामि। ज्ञानरूपाय चक्षुषे मणिभद्रं कर्णाभ्यो त्वं चरणारविन्द जुगले समस्ते सदन्ति श्रेयं दिव्यं चक्षुरावतंसं परिविघ्नमस्तु। पुण्यहं पुण्यं वस्तु विज्ञापन मोचतं गोब्राह्मणभ्यो राज्ञप्रजानं कर्म सम्पूर्णात् शुभं भवन्तु शुभं भवन्तु। वटुते सदन्ति श्रेयं दिव्यं चक्षुरावतंसं परिविघ्नमस्तु। नमस्ते प्रदवानं ज्ञानरूपाय चक्षुषे सहस्रधाराय सहस्रमूर्तवे सहस्र सदन्ति श्रेयं ज्ञानरूपाय चक्षुषे। बोले श्री सद्गुरु साईनाथ महाराज की जय। ओम ध्याये सदा परिविघ्नमस्तु सर्वाभि नारायण रक्षाकां निमेस्तवद्भ्यो परम पवित्र एतास्त विद्यन्ते श्रेयं देवीभ्यं चक्षुरास्ते पंकजाख्ये कंठदेशे निवेशयं नमामि। ओम सद्यन्ति श्रेयं सन्ति कर्णमसि सन्ति कर्णमसि नमामि देवस्त्वः पुनर्गर्भस्त्वं द्वितीय वसन्तु नेन नमामि देवेस्तं सहस्रधाराय सहस्रमृतवे सहस्रशिरसि बाहवे। ଘିଅ ହେଉଛି ଲକ୍ଷ୍ମୀ ଘିଅ, ସେଟା ହେଉଛି କିରୋସିନି ମିଶା। ମୁଁ ଚେକ୍ କରିସାରିଲିଣି। କ'ଣ ପାଇଁ କହିଲେ ଯେତେବେଳେ ଦୀପ ଜଳେ ମାନେ ସେଟା ବଳିତା ସହିତ ଜଳିବ, ଆଉ ଗ୍ୟାସ୍ଟା ବି କିରୋସିନି ମିଶା ଅଛି। ଲକ୍ଷ୍ମୀ ଗୋଟେ ଘିଅ ବାହାରିଛି ନୂଆ ଗୋଟେ। ତାମାନେ ଏମିତି ଆପଣ ଲଗଉ ଲଗଉ ଧରି କାଠ ସହ ଭର୍ତ୍ତିକି ଜଳିବ, ତାପରେ କିରୋସିନି ଆଉ କ'ଣ ଜଳିବ। ସେଇଟା ବାହାରିଛି ଆକ୍ଚୁଆଲି सहस्रधाराय सहस्रमूर्तवे सहस्रशिरसि बाहवे। नमस्कार।